चेतनः तिष्ठतु मम प्रिय भवतः हिताय वक्षयामि। गुरुं सम्पूर्णतया अन्वेष्टुम भवतः हिताय वक्षयामि। शब्देषु निबज्जय गुरुं पश्यतु भवतः हिताय वक्षयामि। तं गुरुं सेवा धारयतु भवतः हिताय वक्षयामि। गुरुचरणामृतपिब भवतः हिताय वक्षयामि। गुरुप्रसादं खादतु भवतः हिताय वक्षयामि। गुरु आरक्षिक करोतु भवतः हिताय वक्षयामि। शरीरं मनश्च अर्पणं कुरुत भवतः हिताय वक्षयामि। गुरुवचनम् आज्ञापयतु भवतः हिताय वक्षयामि। गुरुं प्रसादयतु भवतः हिताय वक्षयामि। नित्यं भजनं कुर्वन्तु नियमतरूपेण भवतः हिताय वक्षयामि। प्राणिनां प्रति करुणा हृदये धारयन्तु भवतः हिताय वक्षयामि। मा क्षतिं कुरुत त्वं कस्माचित् भवतः हिताय वक्षयामि। वचनैः व्यङ्ग्यं मा कुरुत भवतः हिताय वक्षयामि। कुटुं न ध्वनयतु भवतः हिताय वक्षयामि। सर्वेषां सुखम् आनयतु भवतः हिताय वक्षयामि। नाम अमृतं रसं पिबन्तु भवतः हिताय वक्षयामि। विनयं क्षमा च मनसि धारयन्तु भवतः हिताय वक्षयामि। चेतनः तिष्ठतु मम प्रिय भवतः हिताय वक्षयामि। गुरुं सम्पूर्णतया अन्वेष्टुम भवतः हिताय वक्षयामि।